इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सुलभः सुखेन लभ्यते प्राप्यते इति सुलभः लभधातोः खल् प्रत्ययः सुलभाय नमः सुव्रतः शोभनं व्रतं यस्य वर्तते सः सुव्रतः वृण्यधातोः अतच प्रत्ययः व्रतम् इति शब्दो लभ्यते अनन्तरं शोभनं व्रतं यस्य वर्तते सः सुव्रतः इति लभ्यते सुव्रताय नमः सिद्धः सिद्धः इत्यत्र सिद्ध धातोः कप्रत्ययः अन्येन केनचित् प्रमाणेन साध्यो नास्ति स्वप्रकाशत्वात् भगवान् स्वतः सिद्धस्वरूपः स्वप्रकाशः इति भावः अनेन अभिप्रायेण सिद्धः इति व्यवह्रियते सिद्धाय नमः शत्रुजित् शत्रून् जयति इति शत्रुजित् ये शत्रवः यद्यपि भगवतः वस्तुगत्या शत्रुः मित्रम् इति नास्ति न मे द्वेष्योऽस्ति न प्रियः इति भगवता एव उक्तत्वात् तथापि शत्रुरिव शत्रुः शातयति इति शत्रुः शतधातोः क्रूनि प्रत्ययः कृन् प्रत्ययः कृन् प्रत्यये शत्रुः इति रूपं भवति यः शातयति अन्यं नाशयति सः शत्रुः एवञ्च दुष्टाः इत्यर्थः दुष्टान् जयति तेषां पराजयं कृत्वा तान् समीचीने मार्गे आनयति इति वा अथवा तान् नाशयित्वा जन्मान्तरं दत्वा पावयति इति वा शत्रुजित् इति शत्रुजिते नमः जि धातोः जि जये इत्यस्मात् क्वि प्रत्यये इदं लभ्यते शत्रुजिते नमः इति चतुर्थ्यां भवति शत्रुतापनः शत्रून् तापयति इति शत्रुतापनः तापयति इत्युक्ते तापं जनयति इत्यर्थः शत्रूणां तापनः शत्रुतापनः तप धातोः निजन्तं कृत्वा कर्तरि लुट् प्रत्ययः कर्तव्यः तापनः इति भवति तत्र शत्रुतापनाय नमः अनन्तरं न्यग्रोधः तत्र पदच्छेदः अवधेयः न्यग्रोधः इति न्यग्रोधः उदुम्बरः अश्वत्थः चाणूरान्ध्रनिषूदनः इति एवं पदानि भवन्ति तत्र आदौ न्यग्रोधः इति पदं न्यक् इत्यस्य अवाक् इत्यर्थः अवाक् रोहति इति न्यग्रोधः न्यक् रोहति इति न्यग्रोधः अधस्तात् अधस्तात् रोहति रुहधातोः अच् प्रत्ययः रोहः इति भवति न्यग्रोधः इति शब्दो लभ्यते अनेन किं सूच्यते इत्युक्ते सर्वेषां भूतानाम् उपरि अयं वर्तते यद्यद् रोहति प्रपञ्चरूपेण विकासं प्राप्नोति तत्सर्वम् अस्य अधस्ताद् वर्तते इति कथनेन भगवतः सर्वोपरि विद्यमानत्वं प्रतीयते तेन अभिप्रायेण भगवान् स्तूयते इति अथवा सर्वाणि भूतानि न्यक्कृत्य निजमायया रुणद्धि आवृणोति रुणद्धि इत्यस्य प्रतिबन्धं करोति आवृणोति इत्यर्थः इत्थमपि व्याख्यानं कर्तुं शक्यते सर्वाणि भूतानि न्यूनीकृत्य इत्युक्ते स्वाधीनानि कृत्वा स्वकीयया मायया आवरणं करोति इति वा भगवतः अयं महिमा लभ्यते तेन भगवान् न्यग्रोधः इति शब्देन स्तूयते रुधधातोः अच् प्रत्ययः न्यग्रोधाय नमः उदुम्बरः इति तदनन्तरं नाम अभिशब्दे इति धातोः घञ् प्रत्यये कृते अम्बः अम्बः इति शब्दो भवति अम्बः इत्यस्य शब्दः इत्यर्थः अम्बः तथा कप्रत्ययः भवति तं राति आदत्ते इत्यर्थे कप्रत्ययो भवति अम्बरः राधातोः कप्रत्ययः अम्बं राति इति अम्बरः एतादृशः विग्रहः प्रदर्श्यते उद्गतः तस्मादपि उद्गतः अम्बरादपि उद्गतः उदुम्बरः इति इत्यादि विवक्षा वर्तते अथवा उदुम्बरशब्देन अन्नम् उच्यते रूढ्या अन्नम् इत्यर्थः स्वीक्रियते अन्नरूपेण जगत् पोषयति भगवान् अन्नतादात्म्यारोपं कृत्वा भगवान् उदुम्बरः
स्तूयते उदुम्बराय नमः। अनन्तरम् अश्वत्थः इति श्वः न स्थाता इति अश्वत्थः। विनश्यन् अयं प्रपञ्चः अश्वत्थः इति कठोपनिषदि गीतायां च उक्तं। तत् तादात्म्यारोपं कृत्वा भगवान् अपि अश्वत्थः इति स्तूयते। प्रपञ्चस्तु श्वः न तिष्ठति विनश्वरत्वात् इति कृत्वा प्रपञ्चस्य इदं नाम वस्तुगत्या तत् तादात्म्यारोपेण भगवतः अपि नाम इदं क्रियते अश्वत्थाय नमः। चाणूरान्ध्रनिषूदनः। चाणूरसंज्ञः अन्ध्रः। चाणूरान्ध्रः। चाणूरनामकः कश्चन अन्ध्रः। अन्ध्रो नाम जनपदः, जनानां वासस्थानं। तत्र ये भवन्ति ते अन्ध्राः। अन्ध्रः अथवा यः तथा वर्तते सः अन्ध्रः। चाणूरसंज्ञः अन्ध्रः चाणूरान्ध्रः इति। तं निषूदितवान् इति चाणूरान्ध्रनिषूदनः। नि उपसर्गपूर्वकात् सुदधातोः कर्मणि विप्रत्ययः। चाणूरान्ध्रनिषूदनः। दुष्टं मारितवान् नाशितवान् इत्यर्थे चाणूरान्ध्रनिषूदनः कथानुसारेण भगवतः नाम प्रयुज्यते। चाणूरान्ध्रनिषूदनाय नमः।